भगवते वासुदेवाय। ओम श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता अथ एकादशोऽध्यायः विश्वरूपदर्शनयोगः। अर्जुन उवाच मदनुग्रहया परमं गुह्यमध्यात्मसंगितं यत्तयोक्तं प्रशस्तेन मोहोऽयं विगतो मम। भवाप्ययौ हि भूतानं श्रुतो विस्तरशो मया ततः कमलप्रत्यक्ष महात्म्यमपि चाव्ययम्। एवमेतद् यथा तथा त्वमात्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपमैश्वरं पुरुषोत्तम। मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोऽथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च। पश्येदित्यन्वसुरुद्रा नशिनौ मरुतस्तथा बाहुन्यदृष्टपूर्वाणि पश्यश्चर्याणि भारत। इहैकस्तं जगत्कृत्स्नं पश्यद्य सचराचरं मम देहे गुडाकेश यच्चन्यद् द्रष्टुमिच्छसि। न तु मां शक्यसे द्रष्टुम् अनेनैव सचक्षुषा दिव्यं ददामि ते चक्षु पश्य मे जोगमैश्वरम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकद्युतायुधं दिव्यमाल्यम्बरधरं दिव्यगन्धानुलेपनं सर्वैश्वर्यमयं देवमनन्तं विश्वतोमुखं। दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा अद्भासस्तस्य महात्मनः। तत्रैकस्तं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा। ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवं स्तव देवदेहे सर्वांस्तथा भूतविशेषः ब्रह्माण्डमीशं कमलासनस्थ मृषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहोदरवक्त्रनेत्रं पश्यामि तं सर्वतोऽनन्तरूपं। नान्तानगाध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप। किरीटिनं गादिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि तं दुर्निरीक्ष्यं समन्ता दीप्तानलार्कद्युतिमप्रमेयं। त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं। त्वमव्ययः शाश्वतधर्मगुप्ता सनातनस्तं पुरुषो मतो मे। अनादिमध्यान्तमनन्तवीर्यमनन्तबाहुं शशिसूर्यनेत्रं पश्यामि तं दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्। द्यावापृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वा दृष्टाभूतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन्।
अमीहितं शूरसङ्घा विसन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्ता महर्षिसिद्धसङ्घा स्तुवन्ति तं स्तुतिभिः पुष्कलाभिः रुद्रादित्या वा सवजे च सद्या विश्वेशिनौ मारुतश्चोष्मपाश्च गन्धर्वदख्यासुरसिद्धसङ्घा वीक्ष्यन्ते तं विस्मितस्यैव सर्वे रूपं महते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहुतरं बहुदष्टकराळं दृष्ट्वा लोका प्रव्यथितास्तथाहं नभस्पृशं दीप्तमनेकवर्णं व्यताननं दीप्तविशालनेत्रं दृष्ट्वा हि तं प्रव्यथितन्तरात्मा धृतिं न विन्दामि समं च विष्णो दष्ट्राकराळानि च ते मुखानि दृष्टैव कालानलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास अमी च तं धृतराष्ट्रस्य पुत्रा सर्वे सहेवावनिपालसङ्घे भीष्मो द्रोणासुतपुत्रस्तथासौ सहास्मदीयैरपि जोधमुखे वक्त्राणि ते त्वरमणा विसन्ति दष्ट्राकराळानि भयानकानि केचिद् विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुतमङ्गे यथा नदीनां बहवोऽम्बुवेगा समुद्रमेवाभिमुखा द्रवन्ति तथा तदपामि नरलोकवीरा विसन्ति वक्त्राण्यभिर्ज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विसन्ति नाशाय समृद्धवेगा तथैव नाशाय विसन्ति लोका स्तवापि वक्त्राणि समूढवेगा लेलीहसेग्रासमाना समन्ता लोकान् समग्रान् वदनैर्जलाभिः तेजोभिराप्योर्ज जगत्समग्रं भासस्तवोग्रा प्रतपन्ति विष्णु आख्याहि मे को भवनुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्त ऋतेऽपि तं न भविष्यन्ति सर्वे जीवस्थितास्पात्यनिकेषु जोधा तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुक्त्वा राज्यं समृद्धं मयैवेते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयाद्रथं च कर्णं तथान्यानपि जोधवीरान् मया हतं स्तं जहिमा व्यथिष्ठा युध्यस्वजेता शिरणे सपत्नान् सञ्जय उवाच एतत् श्रुत्वा वाचनं केशवस्य कृताञ्जलिर्वेपमानकिरीटी नमस्कृत्य भूय एवाह कृष्णं सगद्गदं
अर्जुन उवाच स्तने हृषिकेश तव प्रकृत्या जगत्प्रहृष्यत्यनुरजते च रक्ष्यासि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घा कस्माच्च तेन नमरान्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमाख्यरं सदसतत्परं जत् त्वमादिदेवं वा पुरुषो पुराण त्वमस्य विश्वस्य परं निधानं वेदासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्जमोऽग्निर्वरुणः प्रजापतिस्तं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्तं सर्वं समाप्नोषि ततोऽसि सर्व सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे जादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि जच्चाबहासार्थमसत्कृतोऽसि विहारसज्जासनभोजनेषु एकोऽथवाप्यचिततत्समख्यं तत्क्षामये त्वामहमप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान् न तत्समोऽस्त्यभ्यधिकः कुतोऽन्य लोकत्रयेऽप्यप्रतिमा प्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीड्यं पितेव पुत्रस्य सखेव सख्यु प्रिया प्रियाया हृषिदेव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गादिनं चक्रहस्तं मिच्छामि तं द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं जन्मे तदन्येन न दृष्टपूर्वं न वेदयज्ञाध्ययनैर्न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपशक्यहं नृलोके द्रष्टुं तदग्नेन कुरु प्रवीर मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमिदृं ममेदं व्यपेतभीपीतमाना पुनस्तं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्टेदं मनुष्यरूपं तव सौम्यं जनार्दन
इदानीमस्मि संवृता सचेता प्रकृतिं गतः। श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि जन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। नाहं वेदैर्न तपसा न दानेन न चेज्जया शक्य एवं विधो द्रष्टुं दृष्टवानसि मम यथा भक्त्या त्वनन्यया शक्य अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु जसमामेति पाण्डव। ओम तत्सदित्। श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूपदर्शनयोग नाम 11 अध्यायः। हरि ओम तत्सत्।